षड्वेदांगेषु निरुक्तम अर्थशास्त्रम कथ्यते। निरुक्तम विना वैदिक दुर्बोध शब्दानाम अर्थबोधो न भवति। निरुक्त शास्त्रे चतुर्विधानां पदानां नामाख्यातोपसर्ग निपातानां विषयेपि निदर्शनं वर्तते। यथा किं च नाम भवति, कथं च भवति, आख्यातं कथं भवति, तथैव उपसर्गाणां कार्यं किं, निपातानाम् अर्थभेदः कथम् इति चतुर्षु पदेषु आख्यातं महत्वपूर्णं पदमस्ति। आख्यातस्य परिभाषां कुर्वन् कथयति यास्कः भावप्रधानम् आख्यातम्, अर्थात् यत्र भावस्य प्राधान्यं भवति तस्य तदेव आख्यातं भवति। आख्यात शब्देन क्रिया ज्ञायते। आख्याते भावस्य प्राधान्यं भवति, अतः भावः किम् इति जिज्ञासा भवति। अतो भावस्य परिभाषां लिखन् यास्को वदति भवति इति भावः आस्ते, शेते, व्रजति, तिष्ठति इति शब्दैः क्रियापदैः भावप्राधान्यं ज्ञायते। अस्य एव भावस्य षड् विकाराः भवन्ति। अनेन चिन्तनेन प्रभावितो भूत्वा यास्कः पूर्ववर्तिनः वैयाकरणस्य वार्ष्यायणी नामकस्य मतं स्थापयन् कथयति षड्भाव विकाराः भवन्ति इति वार्ष्यायणी। जायते, अस्ति, विपरिणमते, वर्धते, अपक्षीयते, विनश्यतीति। एतेषां षड्विकाराणां विषये अनेन प्रकारेण क्रमशः चिन्तनं कर्तुं शक्यते। जायते, जायते इति शब्देन क्रियायाः आदिमः भावो ज्ञायते। यथोक्तं जायते इति पूर्वभावस्य आदिमाचष्टे, नापरं भावमाचष्टे न प्रतिषेधति। तात्पर्यमिदं यत् जायते इति शब्देन क्रियायाः यत् आदिमं प्रथमस्वरूपं भवति तस्य बोधो भवति। क्रियायाः उत्पत्तिः इति स्वीक्रियते। अनेन शब्देन प्रथम भावस्य अनन्तरं द्वितीय भावस्य बोधो न भवति। अपरं द्वितीयं भावं न बोधयति, न प्रतिषेधति। एवं जायते इति शब्देन क्रियायाः उत्पत्तिः तस्य प्रथमः भावः ज्ञायते। अस्ति, षड्भाव विकारेषु अस्ति द्वितीयः भावविकारः अस्ति। अस्ति इति पदं जातस्य उत्पन्नस्य अस्तित्वं बोधयति, सत्त्वस्य अवधारणमात्रं कथयति। अस्ति इति विकारस्य लक्षणं प्रतिपादयन् यास्को वदति अस्ति इति उत्पन्नस्य सत्त्वस्यावधारणम्। अस्ति इति विकारः अग्रिमस्य विपरिणाम नामकस्य विकारस्य विषये न बोधयति न च प्रतिषेधति। तात्पर्यमिदं यत् यदा वस्तुनः उत्पत्तिः भवति तस्याः उत्पत्तेः अवधारण विषये एषः विकारः बोधयति। विपरिणमते, षड्विधेषु भावविकारेषु विपरिणामः तृतीयः विकारः। अनेन विकारेण ज्ञायते यत् तत्त्वात् अप्रच्यवमानस्य वस्तुनः विकारः। अर्थात् क्रियायाः यदा उत्पत्तिः भवति पुनः सिद्धिः भवति, तदनन्तरं तस्यां पुनः विकारो भवति। अतः अस्य विकारस्य नाम विपरिणामः। आचार्य यास्कः विपरिणामस्य परिभाषाम् अनेन प्रकारेण प्रस्तौति। विपरिणमते इति अप्रच्यवमानस्य तत्त्वात् विकारम् इति। विपरिणमते इति क्रिया विकारः अग्रिमस्य वर्धते इति विकारस्य विषये किमपि न कथयति, न निषेधति। वर्धते, षड्भाव विकारेषु वर्धते इति चतुर्थः भावविकारः। आचार्य यास्कः वर्धते इति विकारस्य लक्षणम् एवं प्रस्तौति यत् वर्धते इति स्वाङ्गाभिच्चयम् संयौगिकानां वार्थानां
वर्धते विजयेन इति वा वर्धते शरीरेण इति वा। वर्धते इति पदेन कस्यचित् वस्तुनः वृद्धिः ज्ञायते। स्वस्य अंगस्य वृद्धिः, शरीरेण वृद्धिः, धनेन वृद्धिः, विजयेन वृद्धिः। एवमेव वर्धते इति पदेन क्रियायाः वृद्धिः ज्ञायते। भिन्न भिन्न पदार्थानां संयोगेन वर्धनं भवति। तात्पर्यमिदं यत् क्रियायां यत्र वृद्धिः भवति तत्र वर्धते भावः स्वीक्रियते। अपक्षीयते। षड्भाव विकारेषु पंचमोऽयं विकारः। क्रियायाः यदा अपक्षयः भवति तदा अपक्षीयते इति विकारः स्वीक्रियते। आचार्य यास्केन लिखितं यत् अपक्षीयते इति एतेनैव व्याख्यातः प्रतिलोमम्। तात्पर्यमिदं यत् क्रियायाः वर्धते इति यः भावः तस्य विपरीतरूपेण अस्य अपक्षीयते इत्यस्य भावः स्वीक्रियते। क्रियायाः यत्र वर्धनस्य क्षयः तत्र अपक्षयः भवति। अनेन अपक्षीयते इति विकारस्य भावः स्वीक्रियते। विनश्यति। षड्भाव विकारेषु अन्तिमः विकारः विनश्यति अस्ति। अनेन विकारेण क्रियायाः समाप्तिः स्वीक्रियते। एषः विकारः पूर्वभावस्य विषये किमपि न बोधयति न प्रतिषेधति। आचार्य यास्कः विनश्यति इति भावविकार विषये लिखति। विनश्यति इति अपरभावस्य आदिमाचष्टे न पूर्वभावमाचष्टे न प्रतिषेधति। निष्कर्षः। अनेन प्रकारेण आचार्य यास्कस्य दृष्ट्या षड्भाव विकाराः भवन्ति। जायते, अस्ति, विपरिणमते, वर्धते, अपक्षीयते, विनश्यतीति वा। क्रियायाः उत्पत्तेः आरभ्य समाप्तिपर्यन्तं ये केऽपि विकाराः परिवर्तनानि च भवन्ति ते एतेषु एव विकारेषु गण्यन्ते। एतद् अतिरिक्तं ये अन्ये भावविकाराः यदि भवन्ति तेषाम् अपि एतेषु एव विकारेषु अंतर्भावः भवति। पृथक्तया अन्य भावविकारः न स्वीकरणीयः।